यवनः प्राज्ञादिशः कौशलः कर्णाटात् समस्तदेशवनिदाः कुर्वन्तु वान्मङ्गलम् सावधानाः सुमुहूर्ते सावधानाः सुलग्ने सावधानाः देवेन्द्रादि समस्तदेवतगणास्तद्वप्रसत्याशिषः मन्वादिस्फुटजोरुगादिनिगम वाद्याश्च नानाविधाः मन्दारादि समस्तकल्पतरवश्चिन्तामणिः सर्वदा षट्शास्त्राणि च कामधेनुरनिशं कुर्वन्तु वान्मङ्गलम् सावधानाः सुमुहूर्ते सावधानाः सुलग्ने सावधानाः अष्टाशीतिसहस्राणां दशभुवनानाम् अनेककोटिब्रह्माण्डानाम् अग्नियमनिर्वर्णवायुकुबेरैशानाः ज्येष्ठलोकबालकानाम् कोटिमनमयानुबन्धजाज्वल्यमाननारायण पादारविन्द सन्दोहानाम् त्रिंशत्कोटि देवतानाम् त्रयगास्यमरीच पावनजाबालगौतमुपतिष्ठयाज्ञवल्क्य भृग्वादिमुनीनाम् पमन्तरमृगासिकास्तुपसौदान्तराल गोपुरावरण प्राकार रत्नवेदिकादि महामण्डपानाप्तोर्यामदान्तपनादि महायज्ञानाम् नित्योत्सव वृक्षोत्सव मासोत्सव संवत्सरोत्सवादि महामहोत्सवानालायर प्रबंध निर्गमीमांस वेदांत भाष्यागमादि शब्दशास्त्राणाम् भारत भागवत रामायण पाञ्चरात्र अष्टादश पुराणादीनाम् मुक्तगतकूल विचित्रवलय दौर्वाङ्गुरकुङ्कुमगौरोदन कपूरकस्तूर्यादि शोभन द्रव्याणाम् वाचनाङ्कुरारोपण तीर्थान्वयभिरीधारण यागोपकरण कुंभस्थापन देवतात्पान देवता महोत्सवाज्यष्टोत्तर शतसंविदा सारानेन श्री पांचरात्र शास्त्रोक्त प्रकारेण लग्नस्य तिथि वार नक्षत्र लग्न होरा द्रेक्काण नवांश द्वादशांश त्रिंशांश त्रिंशदंशकानाम् निरन्तरोनुकूलानां शुभशोभनानां स्वस्ति सर्वे ग्रहाः शुभनक्षत्रयुक्ताः शुभ एकादशस्थाः भवता वरदास्तु मुहूर्ताः सुप्रसन्ना भवता भवतु।